स्वस्तिका पुत्र अस्ति कोशे अस्ति धनम कुत्र अस्ति लेखनी कुत्र अस्ति बहु उत्तम इदानीं स्यूतः अस्ति स्यूतः अस्ति घटः अस्ति घटः कुत्र अस्ति घटः कुत्र अस्ति अध्यापिकाः सन्ति
विद्यालये क्रीडाङ्गणं विद्यालये क्रीडाङ्गणमस्ति विद्यालये श्वेतफलकानि सन्ति विद्यालये छात्राः सन्ति विद्यालये छात्राः सन्ति विद्यालये कृष्णफलकम् अस्ति विद्यालये महिलाः सन्ति विद्यालये ग्रन्थालयम् अस्ति ईश्वरः ईश्वरे ईश्वरः ईश्वरे देशः देशे देशे भारतदेशे चेन्नैनगरमस्ति भारतदेशे गङ्गानदी प्रवहति भारतदेशे हिमालयः अस्ति देशः देशे पर्वतः पर्वते विद्यालयः विद्यालये मार्गः मार्गे मार्गः मार्गे ग्रामः ग्रामे ग्रामे ग्रामः ग्रामे अनन्तरं वनम् काव्यं काव्यं काव्ये मित्रं मित्रे मन्दिरं मन्दिरे मन्दिरे नगरं नगरे नगरं नगरे भवनं भवने गृहं गृहे माता अस्ति गृहे वदन्तु गृहे अन्य के सन्ति गृहे पूर्णवाक्य गृहे पिता अस्ति गृहे अग्रजा अस्ति गृहे गृहे पुस्तकानि सन्ति गृहे अरे चित्राणि अरे माता अस्ति मातामही अस्ति पितामहः अस्ति पितामही अस्ति गृहे घटी अस्ति अस्ति एव उत्तमं गृहे घटी अस्ति गृहे चित्राणि सन्ति गृहं गृहे भवनं भवने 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 कार्यालयः अस्ति भवने जनाः सन्ति भवनं भवने पुस्तकं पुस्तकं पुस्तके पुस्तकं पुस्तके अनन्तरं किञ्चित् अम्बा अम्बायां अम्बा अम्बायां भाषा भाषायां भाषा भाषायां पत्रिका पत्रिकायां कथा अस्ति पत्रिकायां किम् अस्ति पत्रिकायां चित्राणि सन्ति पत्रिकायां वार्ता अस्ति पत्रिका पत्रिकायां सभा सभायां सभायां जनाः उपविशन्ति सभा सभायां वाटिका वाटिकायां वाटिका वाटिकायां भोजनशाला वाटिका जानाति वा वाटिका शिवन वाटिका शिवन वाटिका शिवन वाटिका पनगल वाटिका पनगल वाटिका शिवन वाटिका लाल बाग वाटिका बेंगलुरु लाल बाग वाटिका वाटिका भोजन भोजन वाटिकायां पुष्पाणि सन्ति वाटिकायां वृक्षाः सन्ति वाटिकायां बालकाः क्रीडन्ति वाटिकायां जनाः भ्रमणं कुर्वन्ति वाटिकायां जनाः भ्रमणं कुर्वन्ति वाटिका वाटिका भोजनशाला बहु इष्टं भोजनशाला भोजनशालायां भोजनशालायां भोजनशाला भोजनशाला भोजनशालायां भोजनशालायां भोजनमस्ति भोजनशालायाम् इड्लि अस्ति
खाद्यानि सन्ति भोजनशालायां मिष्टान्नमस्ति वा उत्तमं मिष्टान्नमस्ति भोजनशालायां बहु उत्तमः विषयः गायिका गायिकायां नौका नौकायां नौकायां जनाः सन्ति नौकायां जनाः सन्ति नौका नदी अस्ति नौका नद्या नौका गच्छति भगिनी दूरवाणी संख्या अस्ति अथवा संख्याः सन्ति गति गत्या लेखनी लेखन्या सर्वे वदन्तु मुखम् उद्घाटयामः चेदेव भाषणं भवति
अत्र कदाचित् वाक्यं मस्तके भवति मस्तके भवति किन्तु तद् बहिः आनेतव्यं मस्तके वाक्यं भवति एव ज्ञानमस्ति इति कारणात् तत्र वाक्यं भवति किन्तु आङ्ग्लभाषायां मौतिम् इति वदति किल मौतिम् आवश्यकं मस्तके भवति चेत् भाषणं न भवति ज्ञानं भवति ज्ञानं भवति किन्तु भाषणं मुख उद्घाटनेनैव भाषणं भवति अतः यद्यपि वयं जानीमः नदी मीनः नद्यां अत्र स्फुरति एव तद् पर्याप्तं न मुखम् उद्घाट्य एकैकपदं वाक्यं वक्तव्यम् उत्तमं अस्ति द्रोणी द्रोण्यां जलम् अस्ति अनन्तरं भवनं कार्यालयः अस्ति मन्दिरं मूर्तिः विमानं चालकः कङ्कणं वज्रं कङ्कणं वज्रं कङ्कणे वज्रम् अस्ति पुस्तकं श्लोकः पुस्तके श्लोकः अस्ति अहं कार्यालयः कार्यं करोमि वाक्यम् अहं कार्यालये कार्यं करोमि वित्तकोशः अहं वित्तकोशे कार्यं करोमि आपणः अहं आपणे कार्यं करोमि न्यायालयः अहं न्यायालये यन्त्रागारम् अहं यन्त्रागारे कार्यं करोमि अहं यन्त्रागारे कार्यं करोमि बालकः विद्यालये पठति प्रश्नवाक्यं बालकः कुत्र पठति बालकः माता गृहे अस्ति पूवं नदी चेन्नै नगरे अस्ति चेन्नै नगरे नास्ति वा अस्ति जलं नास्ति किन्तु नदी अस्ति अनन्तरं कपालीश्वरमन्दिरं कुत्र अस्ति मैलापूर् नगरे अस्ति कपालीश्वरमन्दिरं नगरे अस्ति चेन्नै नगरं कुत्र अस्ति चेन्नै नगरं तमिळ्नाडुराज्ये अस्ति चेन्नै नगरं भारते अस्ति चेन्नै नगरं तमिळ्नाडुराज्ये अस्ति दक्षिणभारते अस्तु भारते अस्ति दक्षिणभारते अस्ति बहु उत्तमम् इदानीम् अहं वदामि मम गृहं भारतदेशे अस्ति वदामि भवन्तः पृच्छन्तु भवतः गृहं कुत्र अस्ति पृच्छतु मम गृहं भारतदेशे अस्ति भारतदेशे कुत्र अस्ति भारतदेशे न तमिळ्नाडुराज्ये अस्ति तमिळ्नाडुराज्ये चेन्नै नगरे अस्ति चेन्नै नगरे के के नगरे अस्ति के के नगरे लक्ष्मणस्वामी मार्गे अस्ति लक्ष्मणस्वामी मार्गे अय्यप्पमन्दिरस्य समीपे अस्ति अय्यप्पमन्दिरस्य समीपे कुत्र अस्ति प्रश्नवाक्यं पृच्छतु वा अय्यप्पमन्दिरस्य समीपे तृतीयभवने अस्ति तृतीयभवने कुत्र अस्ति प्रश्नः